Namaste everyone, welcome to Kalaspurti channel Art Inspiration. Before we are going to the video, please like, share, subscribe హాయ్ our ఫ్రెండ్స్, channel. అందరూ బాగున్నారా అండి? ఇవాళ మేము నిర్వాణ శతకం పాటని పాడబోతున్నాం. ఆ పాటని విని ఎలా ఉందో కమెంట్ సెక్షన్లో తప్పకుండా చెప్పండి. मनोबुद्ध्यहङ्कारचेता विनाहं न च श्रोत्रजीवे न च ज्ञाननेत्रे न च व्योममूले न तेजो न वायु चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै पञ्चवायु न वा सप्तधातुर्न वा पञ्चपोष न वात्मानिपादं न चोपसपायु चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं न मे द्वेषरागो न मे लोभमोहो मदो नैव मे नैव मात्सर्यभावः न धर्मो न चात्रो न कामो न मोक्षः चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न मेदं न वेदा न यज्ञः अहं भोजनं नैव भोजं न भोत चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं न मृत्यो न शङ्का न मे जातिभेदः पिता नैव मे नैव मासाय जन्म न बन्धुर्न मित्रं गुरुर्नैव शेषः चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहम् अहं नेत्रिकल्पो विराकाररूपो विभुस्वास्य सर्वत्र सर्वेन्द्रियाणां न च सङ्गतं नैव मूर्ति न मेय चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं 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 शिवोऽहम्